जातस्य ध्रुवकुल एव तुङ्गकीर्तेरङ्गस्य व्यजनिसुतः सवेन नामा तद्दोषव्यतितमतिः स राजवर्यः त्वत्पादे विहितमना वनं गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्यैरुपनीतः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौगे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् कलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्तागे परिमतिदादयोरुदण्डार्दोर्दण्डे परिमतिते त्वमाविरासीः विख्यातः पृथिरिति तापसोपदिष्टैः सूताद्यैः परिणुतभाविभूरिवीर्यः वेनार्त्या कबलितसम्पदं दरिद्रीम् आक्रान्तां निजधनुषा समामकार्षीः भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनुमधुदुहस्त्वम् आत्मानं यजति मकैस्त्वयित्रिदामन्नारब्धे शततमवाजिमेधयागे स्पर्धालुः शतमकयेत्यनीचवेषो हृत्वाश्वं तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौतं मुनिवरमण्डले जुहूषौ रुन्दाने कमलभवे क्रतोस्समाप्तौ साक्षात् त्वं मधुरिपुमैक्षता स्वयं स्वं तद्धत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्तं मुनिनिवहं हितानि शंसन् ऐच्छिष्टाः सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं ददानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द आनन्दचिन्मयने शरणं श्रीचोटानिकर भगवती अम्मये शरणं नारायण अखिलगुरो भगवन् नमस्ते।